भगवद्गीता श्लोकास् धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकः पाण्डवश्चैव किमकुर्वत सञ्जयात्। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। पश्चैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासः भीमार्जुनसमायुधि युयुधानो विराटस्य द्रुपदस्य महारथः। दृष्टकेतुश्चैकितानः काशीराजस्य वीर्यवान् पुरुजित्कुन्तुभोजस्य शैब्यस्य नरपुङ्गवः। युधामन्युश्च विक्रान्तः उत्तमौजास्य वीर्यवान् सौभद्रो द्रौपदेयस्य सर्व